प्रत्ययस्वरूपस्य कथनाय किं कारणम् इति अन्यः विचारः। प्रधानविचारद्वयमेव अत्र मूलतः उपलभ्यते, परन्तु अत्र अवान्तरतया बहवः विचाराः अत्र अन्तर्भवन्ति। एवञ्च एकवारम् अत्र सूत्रार्थं काशिकारीत्या दृष्ट्वा तदनन्तरम् अग्रे सरामः। त्यदादिषु दृशो अनालोचने कञ्च त्यदादिषु उपपदेषु दृशुधातोः दृशेर्धातोः अनालोचने अर्थे वर्तमानात् कञ् प्रत्ययो भवति, चकारात् क्विञ्च। स्पष्टम्। इदानीं त्यदादीनि कानि इत्युक्ते त्यदादीनि सर्वाधिगणे अवान्तरगणपठितानि त्यदादीनि। त्यद् तद् एतत् इदम् इत्यादीनि त्यदादीनि। तत्र सर्वनामगणे एव इमानि त्यदादीनि पठ्यन्ते। तानि कानिचन त्यदादीनि स्वीकृत्य अत्र काशिकाकर्तृभिः उदाहरणं दीयते। त्यादृक् त्यादृशः, तादृक् तादृशः, यादृक् यादृशः। त्यादृक् नाम त्यद् शब्दः, त्यदादौ आद्यः शब्दः। त्यद् इत्येतस्मिन् उपपदे दृशुधातोः क्विन् प्रत्यये सति त्यादृक् इति रूपं भवति। कञ् प्रत्यये सति त्यादृशः इति भवति। नाम त्यद् दृश्यु प्रथमं कणं स्वीकुर्मः। त्यद् दृश्यु कञ् स्वीकुर्मः। त्यद् दृश्यु कञ् अत्र पूर्वोक्तरीत्या समुदायेषु नाम समाससंज्ञा प्रातिपदिकसंज्ञा सर्वं भूत्वा नाम त्यदिव पश्यति इत्यर्थे अर्थः अपि अत्र द्रष्टव्यः। त्यदिव पश्यति नपुंसकलिङ्गे अथवा त्यमिव पश्यति इत्यादिषु अर्थेषु अत्र वृत्तिः। इदानीं त्यद् इत्यस्मात् दृशुधातुः नाम कञ् प्रत्ययः त्यद् दृश्यु कञ् त्यद् दृश्यु आ इत्यस्ति। त्यद् दृश्यु आ इत्यवस्थायां त्यद् इत्यत्र दकारस्य सर्वनाम्नः इति एकं सूत्रमस्ति। नाम सर्वनाम्नः प्रातिपदिकस्य आ इत्यादेशो भवति। अलञ्चस्य इत्यनेन अञ्चस्य दकारस्य आदेशः, तेन दकारस्य आकारादेशे सति त्या आ दृशः सवर्णदीर्घे त्यादृशः सुभादिष्कादिषु त्यादृशः इति रूपं सिद्ध्यति। क्विन् प्रत्यये सति त्यद् इत्यस्मात् दृशुधातोः क्विन् प्रत्ययः त्यद् दृश्यु क्विन्। इदानीं क्विन् प्रत्ययः सरलोपि इति कृत्वा सः लिप्यते। दृश्यु इत्यत्र षकारादेशः व्रश्च भ्रश्च इत्यादि सूत्रेण नाम षकारादेशः मूर्धन्यषकारादेशः तस्य पुनः जस्त्वं कुत्वं च भूत्वा एवं त्यद् इत्यत्र दकारस्य आसर्वनाम्नः इत्यनेन आकारादेशश्च भूत्वा त्यादृक् इति सिद्ध्यति। त्यादृक् त्यादृशः। एवमेव तादृक् तादृशः यादृक् यादृशः। एतावता प्रक्रिया अस्माभिः दृष्टा। इदानीम् अत्र विशेषः सर्वप्रथमविशेषः अत्र नाम सामान्यविचारः, गभीरविचारः अग्रे वक्ष्यते। इदानीं सामान्यविचारः अत्र उच्यते। कञो ञकारः विशेषणार्थः। कञ् इत्यत्र ञकारः अस्ति, सः किमर्थः इत्युक्ते तिड्ढानञ् इति सूत्रे ठक् कञ् कञ् परपः इति अन्ते प्रत्ययाः सन्ति। अत्र कञ् इति अस्ति चेत् तत्र कञ् इत्यनेन अयं प्रत्ययः ग्रहीतुं शक्यते। यदि अत्र कञ् इति नास्ति तर्हि तत्र कञः ग्रहणं न स्यात्। अतः तिड्ढाणिनि सूत्रे कञ् इत्यनेन अस्य ग्रहणं भवतु इत्येतदर्थम् अत्र कञ् इति ञकारः पठितः, अतः अयं कञ् इति प्रत्ययः।
नी प्रत्यय नाम स्त्रीलिंगे तादि एवं स्त्रीलिंगे स्त्रीत्वविवक्षायां त्यादृश तादृश इत्यस्मात् प्रातिपदिकात् स्त्रीत्वविवक्षायां तिष्ठानीति सूत्रेण नीप् इष्टः स च नीप् कदा भवति इत्युक्ते अत्र प्रत्यये ञकारः अस्ति चेदेव नीप् प्रत्ययः भवति। अतः अत्र ञकारः प्रत्यये एव कर्तव्यः इति सिद्धान्तसमाधानम्। अग्रे विचाराः व्याख्यानेषु भवन्ति, इदं समाधानम्। ञकारः किमर्थः इत्युक्ते नीवर्थः तिष्ठामि नीति इत्यत्र अन्ते विद्यमानकञा नी प्रत्ययसिद्ध्यर्थः ञकारः क्रियते। एवञ्च अत्र इदं सम्पन्नं। ञकारः कञो ञकारः विशेषणार्थः ठक् ठन् कन् इति। ठक् ठन् कन् पर्वः इत्यत्र कञः अयं यथा गृह्येत तथा अत्र ञकारः प्रत्यये अवयवत्वेन क्रियते। एवञ्च अत्र अयं सामान्यविचारः सम्पन्नः। इदानीम् अत्र किञ्चित् गभीरविचारः आरभ्यते। गभीरविचारः इत्युक्ते अनालोचने इति किं? प्रथमम् आलोचनपदार्थः एव अत्यन्तं कठिनतमः। किं नाम आलोचनम् इति अग्रे वयं विचारयामः यथाशक्ति। इदानीं नाम तस्य प्रस्तावः क्रियते। अनालोचने इति किम्? तं पश्यति इति तद्दर्शः। तं पश्यति इदानीं तं पश्यति इत्यत्र नाम दर्शनार्थः अस्ति। दर्शनार्थः अस्ति इति कृत्वा अत्र वारणार्थः। अनालोचने इति किं? नाम आलोचनं नाम अत्र एतावता न विवृतम्। आलोचनं नाम ज्ञानं। नाम बहवः अर्थाः सन्ति। ज्ञानमिति वयं सिद्धान्तत्वेन वक्तुं न शक्नुमः। बहवः अर्थाः सन्ति। तत्र अन्यतमः अर्थः ज्ञानम् इति। अनालोचनं नाम ज्ञानार्थभिन्ने अयं कन् प्रत्ययः भवति। इदानीं नाम तं पश्यति तं पश्यति इत्यर्थे अत्र ज्ञानमेव अस्ति इति कृत्वा अत्र अयं कन् प्रत्ययः न भवति। उत्सर्गतया कर्मण्यनिति सूत्रेण अनुभूत्वा तद्दर्शः इति भवति। तद्दर्शः। इदानीं दृश्यति नाम स्वरूपमपि नास्ति इति कृत्वा आसर्वनाम्नः इत्यनेन उक्तः आकारादेशश्च न भवति। आसर्वनाम्नः इति सूत्रेण पूर्वम् अस्माभिः त्यादृक् तादृक् यादृक् इत्यत्र आकारः कृतः। सः आकारः न भवति। किमर्थं न भवति इत्युक्ते दृश वतुषु दृक् इति वा दृश इति वा वतु इति वा यदा परे भवन्ति तदा एव आकारादेशः भवति। इदानीं नाम तमिव पश्यति तमिव इति अर्थः नास्ति। तं पश्यति इत्यर्थे तं पश्यति इत्यर्थे तमिति कर्मण्य उपपदे दृश्यधातोः कर्मण्यनिति सूत्रेण अनुप्रत्ययः नाम तद् अम् दृश्य अन् नाम पूर्वोक्त सर्वा प्रक्रिया समुदायस्य प्रातिसंज्ञा नाम समासंज्ञा प्रातिसंज्ञा सुब्लुक् सर्वं भूत्वा तद् दृश्य आ इति जातम्। इदानीम् अत्र गुणः नाम दृश्य इत्यत्र लघुपदः अयं धातुः इदानीम् अस्ति इति कृत्वा गुणः तेन उरनपरः इति अपरत्वे च सति तद् नाम तत् दर्शु आ इति जातम्। इदानीं दर्शि इत्यत्र दृग्दृश् वतवः न सन्ति इति कृत्वा अत्र आकारादेशः अपि नास्ति। तद्दर्शः इति रूपं सिद्ध्यति। तं पश्यति इत्यर्थे तद्दर्शः। अहमपि तद्दर्शः यदि अहं तं पश्यामि तां पश्यति इत्यपि तद्दर्शः इत्येव चन्द्रशेखरगुरोः इदम् अवश्यं वदेयुः। तां पश्यति इत्यर्थे तद्दर्शः एव तत् पश्यति इत्यर्थेपि तद्दर्शः एव। तं पश्यति तद्दर्शति किमपि वा पश्यति तद्दर्शः। तत्र त्यदादीनि कर्मभूतानि नाम कर्मीभूतानि भवेयुः।
तदा अयं नाम अन् प्रत्ययः भवति। दृश् दृक् वतु रूपाणि न सन्ति इति कृत्वा कञ् वा क्विन् वा न भवति, एवम् आकारादेशोऽपि न भवति। एवञ्च तं पश्यति इत्यर्थे तद्दर्शः। इदानीम् अत्र प्रश्नः, अत्रापि नाम तं पश्यति इत्यर्थे नाम अत्रापि ज्ञानमस्ति खलु। तं पश्यति इत्यर्थेपि नाम दृश्यधातोः अत्रापि अर्थः ज्ञानमित्येव अस्ति, तथा दृश्यते एव इत्युक्ते तत् रूढ्यर्थाः इमे। पूर्वं यथा वयं दृष्टवन्तः तादृगादयः हि रूढिशब्दप्रकाराः, नैव अत्र दर्शनक्रिया विद्यते। रूढिः इति कृत्वा अवयवार्थः नास्ति इत्यर्थः। तादृक् इत्यत्र नाम बालबोधनाय अस्माभिः अर्थः तमेव पश्यति इत्यादि अर्थः उच्यते, परन्तु अयं बालेभ्यः सुख अवगमनाय उक्तः अर्थः एव। अतः वस्तुतः अवयवार्थः नास्ति, समुदायार्थे एव। तदेव अत्र उच्यते तादृगादयः हि रूढिशब्दप्रकाराः, नैव अत्र दर्शनक्रिया विद्यते। नाम अवयवार्थः नास्ति इति कृत्वा दृश्यधातोः नाम ज्ञानार्थः अपि नास्ति इति अत्र सूत्रे नाम सामान्यार्थमुक्त्वा अत्र वार्तिकद्वयम् अत्र उच्यते। समानान्ययोश्चेति वक्तव्यम्। समानान्ययोश्चेति वक्तव्यम्। समान इत्यस्मिन् उपपदे वा अन्य इत्यस्मिन् उपपदे वा सति दृश्यधातुः कञ् प्रत्ययः क्विन् प्रत्ययश्च भवति इति वक्तव्यम्। समानं पश्यति, विग्रहः समानं पश्यति इति सवर्णना इदानीं न सिद्धः, इतोपि अत्र वक्तव्यं, तदग्रे वक्ष्यामः। इदानीम् अस्माकम् अर्थबोधः भवतु इति कृत्वा आपातः एवं विग्रहः उच्यते। इतोपि समानमिव पश्यति, एवं सदृशमिव पश्यति, सामान्यमिव पश्यति, अन्यमिव पश्यति इत्यर्थे। सामान्यमेव पश्यति, अन्यमेव पश्यति इत्यर्थे सामान्यं नास्ति, क्षम्यतां, समानम् इत्येव अस्ति। समानमेव पश्यति, समानमेव पश्यति, अन्यमेव पश्यति इत्यर्थे समानशब्द उपपदे दृश्यधातोः कञ् प्रत्ययः समान दृश्य कञ् इत्यस्ति। इदानीं समान इत्यस्य सभावः भवति, तेन सदृश इति भवति। प्रत्ययः कित् अस्ति इति कृत्वा गुणः नास्ति, सामान्यमेव। एवम् इदानीं अन्यमिव पश्यति इत्यर्थे अन्योपपदपूर्वक दृश्यधातोः कञ् प्रत्ययः अन्यदृश इत्यस्ति। इदानीम् अन्यशब्दः सर्वनामगणे अस्ति, एवं त्यदादि सर्वनामगणे अस्ति इति कृत्वा अत्र किम् सर्वनामः इति सूत्रेण आकारादेशः। आकारादेशे सति अन्यादृशः इति सिद्ध्यति। इदानीम् अन्यशब्दः त्यदादिषु नास्ति, अतः पुनः वार्तिके आरम्भः जातः। त्यदादिषु दृशः अनालोचने इत्युक्तम्। इदानीम् अन्यशब्दः पूर्वमेव अस्ति, सर्वेषु उभय दतम अन्यतर इति पूर्वमेव अस्ति, अनन्तरं त्यदादयः सन्ति इति कृत्वा पूर्वं विद्यमाने सर्वनामसंज्ञके शब्दे नाम अन्य इत्येतस्मिन्नपि कञ् प्रत्ययः इष्टः, अतः वार्तिकम् आरभ्यते। एवं समान इत्यस्य वस्तुतः सर्वादित्वमपि नास्ति, त्यदादित्वमपि नास्ति। त्यदादित्वं नास्ति चेदपि समान इत्यस्मिन् उपपदेपि अयं कञ् प्रत्ययः भवतु इत्यर्थम् इदं वाक्यम् आरभ्यते। सदृक् सदृशः, अन्यादृक् अन्यादृशः। प्रक्रिया पूर्ववत्। क्विन् प्रत्यये समानशब्दे उपपदे दृश्यधातोः क्विन् प्रत्ययः सरलोपि प्रत्ययः समान दृश्यु इत्यस्ति। इदानीं व्रश्च इति सूत्रेण षकारः जस्त्वं, क्विन् प्रत्ययस्य इति सूत्रेण कुत्वम्, एवं समानशब्दस्य सभावः। तेन सदृक् इति नाम चतुर्विकल्पेन रूपद्वयं सिद्ध्यति। एवम् अत्र अन्यत् तृतीयं वाक्यं दृशेः षष्ठ वक्तव्यः।
नाम त्यदादिषु उपपदेषु दृश्यधातुः क्षप्रत्ययोऽपि वक्तव्यः। क्ष इत्येव प्रत्ययः। अत्र एवम् अत्र क्षप्रत्ययः ककारस्य इत्संज्ञापि नास्ति। वस्तुतः लशक् वदन्ति इत्यनेन इत्संज्ञा भवेत्, परन्तु अत्र न भवति। एवञ्च यदा नाम त्यदादिषु उपपदेषु दृश्यधातुः क्षप्रत्ययः क्रियते, त्यग् दृश्यु क्ष, इदानीं पूर्वोक्त सर्वा प्रक्रिया त्यग् इत्यत्र दकारस्य आकारादेशः नाम त्या दृश्यु नाम क्ष। एकं क्षणम्, अत्र अस्माभिः किमपि चक्रितं एकं क्षणम्। अत्र सत्यं सत्यं इतोपि अत्र प्रक्रिया द्रष्टव्या। एकं क्षणम्, वयं किमपि चक्रितवन्तः। अत्र क्षम्यताम्, अत्र दृश्य इत्यत्र नाम शकारः अस्ति, तस्य शकारस्य षत्वं शकारः मूर्धन्यादेशः दृश्यु सा इत्यस्ति। दृश्यु सा इत्यवस्थायां नाम षडोः कस्य इति सूत्रेण शकारस्य ककारादेशः, तेन नाम दृक् सा इति भवति। एवं अत्र एवमेव सदृक्षः अन्यादृक्षः नाम इत्यादीनि रूपाणि भवन्ति। एवञ्च अत्र काशिकामूलं सम्पन्नं, परन्तु अत्र काशिकामाश्रित्य न्यासे पदमञ्जर्यां च बहवः विचाराः पुनः कृताः। इदानीं तान् पश्यामः। एतावत्पर्यन्तं सर्वेषां स्पष्टं वा? प्रश्नः अस्ति तर्हि प्रष्टुं शक्यते, अन्यथा पदमञ्जर्यां प्रविशामः। दृश्यु सा इत्यस्ति। दृश्यु सा इत्यवस्थायां व्रश्चेति सूत्रे दृश्यु सा एवं व्रश्चेति सूत्रेणेव नाम तालव्यषकारस्य मूर्धन्यषकारः, तेन किं भवति? दृश्यु सा इति जातं। दृश्यु सा षडोः कस्य इति सूत्रेण शकारस्य ककारादेशे सति किं जातं? ककारादेशः दृक् सा इति जातम्। इदानीं पुनः दन्त्यसकारस्य पुनः मूर्धन्यषकारादेशः मूर्धन्यषकारादेशः नाम रसाभ्यां समानपदे इति सूत्रेण तेन एवम् उत्तमम् आदेशप्रत्ययो इति सूत्रेण दन्त्यसकारस्य मूर्धन्यषकारः, तेन तादृक्षः सदृक्षः इत्यादीनि रूपाणि सिद्ध्यन्ते। एवम् उत्तमम् एतावत्पर्यन्तं सर्वे अत्र एतत् चिन्तनीयम्। इदानीम् अत्र पूर्वतनकक्षायां वयं किं नाम अपश्यामः इत्युक्ते सन्निपातपरिभाषाम् अपश्यामः। सन्निपातलक्षणः विधिः अनिमित्तं तद्विघातस्य। इदानीम् अत्र तथैव जातं। दृश्यु सा इत्यवस्थायां शकारः कथमागतः? परम्परा बहुपरम्परा अस्ति अत्र। दृश्यु सा इत्यस्ति। दृश्यु सा इत्यवस्थायां प्रथमं सकारं नाम प्रत्ययादिसकारम् एवं धात्वमेव तालव्यषकारं च एतदेव सम्बन्धनिमित्तीकृत्य नाम तालव्यषकारस्य स्थाने मूर्धन्यषकारः सम्पन्नः।
इदानीम् एवं विधः मूर्धन्यषकारः पुनः सकारमेव निमित्तीकृत्य पुनः ककारसम्पन्नः। इदानीम् अयं ककारः कीदृशः? सम्बन्धद्वयनिमित्तिकः। इदानीं ककारः कथमागतः इत्युक्ते सकारम् एवं नाम तालव्यशान्तधातुञ्च निमित्तीकृत्य आगतः। इदानीं तादृशः पुनः ककारसम्पन्नः। एवं विधः ककारः पुनः सकारस्य मूर्धन्यादेशप्रवृत्तः इत्संज्ञा भवति। तदेव साहित्येव शिष्यते। तदेव मया पूर्वमत्र किमपि चर्तमित्युक्तं खलु, साहित्येव तत्र शिष्यते। तदेव मया पूर्वं तदुक्तम्, अनन्तरम् अत्र किमपि चर्तमिति मत्वा पुनः स्थगितं खलु कञ्चित् कालं यावत्। एवञ्च अत्र नाम सकारः षकारककारयोः निमित्तं, एवं चेदपि पुनः ककारः सकारस्य अपाये निमित्तं जातं। नाम सन्निपातपरिभाषायाः अत्र किं अप्रवृत्तिः अस्ति। ककारः सकारं निमित्तीकृत्यैव आगतः। इदानीम् अयं ककारः पुनः सकारनाशे नाम षकार उत्पत्तेः कारणं जातम्। सन्निपातलक्षणविधिः अनिमित्तं तद्विघातस्य, नाम तद्विघातस्य शास्त्रस्य निमित्तं मा भूत् इति परिभाषा। परन्तु अत्र तद्विघातशास्त्रम् इत्युक्ते षकारः आदेशप्रत्ययोः इत्यनेन षकारः, तस्य निमित्तमेव इदं जातम्। अत्र अप्रवृत्तिः अङ्गीक्रियते। सन्निपातपरिभाषा अस्ति, परन्तु सा नित्या न भवति, अनित्या। लोके यथा अनित्या शास्त्रेपि अनित्या। लोके एव शास्त्रम्। लोकात् शास्त्रं भिन्नं किमपि न भवति। सर्वमपि शास्त्रं लोकसदृशमेव। व्याकरणं वा मीमांसा वा वेदान्तो लोके या प्रवृत्तिः अस्ति सा प्रवृत्तिः सर्वापि शास्त्रे भवति। लोके कस्यापि नियमस्य वा वचनस्य वा नैयत्यं भवति। सर्वमपि नाम नैयत्यं न भवति। सर्वमपि नाम अस्थिरं सन्दर्भमाश्रित्य भिद्यते। एवं शास्त्रेपि सन्दर्भमाश्रित्य भिद्यते। अत्र सन्निपातपरिभाषा न प्रवर्तते। एवं बहूनि स्थलानि सन्ति यत्र सन्निपातपरिभाषा न प्रवर्तते। एवञ्च केषां प्रश्नः अस्ति वा अत्र काशिकामूले? सामान्यतया पुनः क्षणमेकं वदामि, तदनन्तरं भवताम् इतोपि स्पष्टता स्यात्। अत्र दृश्यधातोः नाम कञ्जु क्विन् प्रत्ययो विधीयते। दृश्यधातुः कीदृशः भवेत् इत्युक्ते नाम नाम त्यदादि उपपदकः भवेत्। त्यदादीनि उपपदत्वेन भवेयुः इति एकम्। अन्यत् किम् इत्युक्ते आलोचनमित्यर्थः मा भूत् इति एकम्। इदानीं कञ् ञकारः किमर्थः, आलोचनं नाम किम् इति अस्माभिः इतोपि चिन्तनीयं। तदत्र व्याख्यानेषु इतोपि गभीरतया उच्यते। इदानीं केषामपि प्रश्नः अस्ति तर्हि प्रष्टुं शक्यते, अन्यथा वयम् अग्रे सरामः। इदानीं न्यासः पूर्वं वयं केवलं काशिकामूलं स्ववचोभिः किञ्चित् सामान्यतया दृष्टवन्तः। न्यासपङ्क्तिरेव न पठिता खलु। कापि व्याख्या नाश्रिता, सामान्यतया सूत्रात् अर्थः कः भवति, उदाहरणानि कानि भवन्ति, तत्र प्रक्रिया कीदृशी भवति इति आपाततः उक्तं, तावदेव। इदानीं न्यासे पुनः प्रक्रिया उच्यते। मया उक्तविशेषाश्च इतोपि स्पष्टम् उच्यन्ते पङ्क्तिभिः। एवं भवतु। इदानीम् आलोचनशब्दविचारः महान् भवति अत्र। एवं कन् इत्यत्र ञकारः किमर्थः इति लघीयान् विचारः। प्रथमम् आलोचनं नाम किम् इत्येव आलोचनीयम्। आलोचनं नाम किम् इति ज्ञायते तर्हि अनालोचनपदार्थः ज्ञायते।
आलोचनं नाम किम् इत्येव स्पष्टं न ज्ञायते। तत्रैव महती चर्चा। वस्तुतः अत्र अस्य सूत्रसम्बन्धः एव नास्ति। एतत् सदृशसूत्राणि बहूनि सन्ति। एवंविध सर्वसूत्राणि आश्रित्य अस्माभिः इदानीं विचारः कर्तव्यः। न्यासे यदस्ति इदानीं तत् पश्यामः। आलोचनमिह चक्षुज्ञानमात्रम् अभिप्रेतम्। अयं सिद्धान्तपक्षः इति नैव मन्तव्यो, अयं कश्चन पक्षः। आलोचनं नाम चक्षुज्ञानमात्रम्। आलोचनं नाम लोचुदर्शने इति धातुः। लोचुदर्शने आङ् इति उपसर्गः। लोचुर्दर्शने इति धातुत्रयमस्ति। अत्र लोचुदर्शने इति लोचु धातुः धातुः कः अस्ति? एकवारं धातुपाठः दृश्यते भवतां निकटे अस्ति तर्हि लोचुदर्शने इत्येव मया पठ्यते, तथैव अहं स्मरामि। लोकदर्शने उभयमस्ति। लोकदर्शने लोचुदर्शने इति उभयमस्ति। लोचुदर्शने लोकदर्शने इत्यस्ति। इदानीं प्रकृते लोचु धातुः आङ्गिचुपसर्गः। आलोचयति। एवं लोचु एवं ओहो एवं लोकते इत्यप्यस्ति। नाम लोकते प्रायः अन्यत्र कनेव अथवा चुरादादेव। लोकदर्शने इत्यस्य लोकते इत्यपि भवति। लोकते चौरादिकधातोः अवलोकनम्। एवं सर्वत्र एवम् अस्य इदानीम् आलोचनम् इत्यस्य अर्थः कः इत्युक्ते किमुक्तं? चक्षुज्ञानमात्रम्। चक्षुज्ञानमात्रम् अभिप्रेतम्। बहवः अर्थाः सन्ति। बहुषु अर्थेषु अत्र कः इत्युक्ते न्यासकाररीत्या पाणिनीनाम् अभिप्रायः चक्षुज्ञानम् इति अत्र सूत्रे। चक्षुज्ञानं मात्रम् अत्र अभिप्रेतः। क्षम्यताम्, अनालोचनं चक्षुज्ञानम् अभिप्रेतम्। आलोचनं नास्ति। अनालोचनं यः चक्षुज्ञानम् अभिप्रेतं। चक्षुर्मात्रज्ञानम् अभिप्रेतम्। दृशुधातोः दृशिर्प्रेक्षणे इत्यर्थः। पुनः तत्र प्रायचुपसर्गपूर्वक ईक्षधातुरस्ति। पुनः ईक्षधातोः दर्शनमेव अर्थः। इदानीं प्रकृते लोचुधातुं स्वीकुर्मः, तत्रापि दर्शनमेव अर्थः। इदानीं लोचुधातोः ईक्षधातोः एवं दृशिधातोश्च समानः अर्थः एव दृश्यते। इदानीं दृशिः ज्ञानसामान्यवाची इति कश्चन सिद्धान्तः अस्ति। दृशिधातोः अर्थः कः इत्युक्ते ज्ञानम् इत्यर्थः। दृशिः ज्ञानवचनः, ज्ञानसामान्यवचनः इत्युच्यते। दृशिधातुः ज्ञानसामान्यवचनः। दृशिधातोः अर्थः ज्ञानम् इत्येव। इत्येव पुनः अवधारणेन इत्यपि दृशिधातोः बहवः दर्शनम् इति पदार्थस्य दृशिधातोः बहवः पदार्थाः सन्ति। अत्र इदमेव सूत्रं तत्र प्रमाणं। धातूनाम् अनेकार्थत्वम् इति वदामः। तत्र प्रमाणं किम् इत्युक्ते इदमेव सूत्रम्। इदमपि सूत्रम्। इदमेव इत्यपि नास्ति। इदमपि सूत्रं धातूनाम् अनेकार्थत्वे प्रमाणम्। यदि दृशिधातोः एक एव अर्थः तर्हि अनालोचने किमर्थं वा पाणिनिः आचार्यः वदेत्? एवम् अत्र अनालोचने इति निषेधं कुर्वता पाणिनिना एतत् सूच्यते धातवः अनेकार्थाः भवन्ति। यः अत्यन्तप्रसिद्धः प्रधानश्च अर्थः वर्तते सः धातुपाठे अग्रिमवर्तिभिः वैयाकरणैः योजितः। वस्तुतः पाणिनिभिस्तावत् धातवः एव पठिताः। भूयेध स्पर्ध इत्येवमेव धातवः पठिताः।
इदानीम् अर्थः न निर्दिष्टः। किमर्थं न निर्दिष्टः इत्युक्ते पाणिनिना कस्य अर्थस्य अत्र वक्तव्यमिति नाम अनियमात् अर्थः न निर्दिष्टः इति वदामः। अर्थः कः? भूसत्ता इति पठामः, एतद्वृद्धो इति पठामः। तर्हि भू इत्यस्य सत्ता इत्येव अर्थः वा इत्युक्ते नास्ति, बहवः अर्थाः सन्ति। कः अर्थः तत्र स्थापनीयः इत्युक्ते तत्र नियमः कल्पयितुं क्लेशः भवति इति कृत्वा नियमं कल्पयितुं पाणिनिभिः अत्र अर्थः न निर्दिष्टः। अग्रिमवर्तिभिः वैयाकरणैः अर्थः निर्दिष्टः। तैरपि धातूनाम् अनेकार्थत्वम् अङ्गीक्रियते। धातवः अनेकार्थाः, तत्र इदं किञ्चित् प्रमाणम्। इदानीं प्रकृते लोचृधातोः ज्ञानमर्थः। इदानीं आलोचनं नाम ज्ञानं, न आलोचनम् अनालोचनं नाम चक्षुज्ञानम् इति अत्र एतैः स्वीकृतं। चक्षुज्ञानम् एव पाणिनीनाम् अत्र अभिमतम् अभिप्रेतम्। अनालोचनमिह चक्षुज्ञानमात्रम् अभिप्रेतं पाणिनिनाम्। यदि तत्र दृशिः न वर्तते एवं प्रत्ययो भवति, नान्यथा। यदि तत्र दृशिः न वर्तते नाम चक्षुज्ञानमात्रे दृशिः न भवति तर्हि तदा अयं कन्यप्रत्ययो वा क्विन्प्रत्ययो वा भवति। दृशिः चक्षुर्मात्रार्थे यत्र भवति तदा कन्यु वा क्विन् वा न भवति। तदेव तं पश्यति इत्यत्र नाम चक्षुर्ज्ञानमात्रम् अस्ति इति कृत्वा तत्र नास्ति इति एतेषां मतम्। यदि तत्र दृशिः न वर्तते नाम चक्षुज्ञानमात्रे दृशिः यदि न वर्तते तदा एव कन्यु प्रत्ययो भवतः, अन्यथा न। उदाहरणानि अत्र उच्यन्ते। त्यादृक् त्यादृशः, दृक् दृश् वधुषु इति अनुवर्तमाने आसर्वनाम्नः इत्यात्वं। नाम त्याद् इत्यत्र दकारस्य, कृञो ञकारः टिट्ठाणिन् इति विशेषणार्थः। तदेव अस्माकं काशिकवचनमपि। यदि कञो ञकारः न कर्तव्यः तदा उदात्तार्थः नकारः कर्तव्यः। यदि कण्यिति न क्रियते तर्हि इदानीं तादृशः इत्यादिषु उदात्तस्वरः इष्टः। उदात्तस्वरार्थम् आदिदात्तस्वरार्थं ञत्वमपेक्षितम् इति वदामः। इत्युक्ते तथा न आदिदात्तत्वम् अत्र इष्टं तर्हि नकारेण सिद्ध्यत्येव। कण् इति वक्तुं शक्यते चेत् पर्याप्तं। कण् निनित्यादेर्नित्यम् इति उक्तं। नित्वा प्रत्ययः यदा भवति तदा पूर्वं विद्यमानं प्रकृतेः आदिदात्तस्वरो भवति इति तस्य अर्थः। इदानीम् अत्र कण् इति प्रत्ययः नान्तः पठ्यताम्। नान्तः पठ्यते चेदपि अपेक्षितः आदिदात्तस्वरः सिद्ध्यति इति अत्र काचित् आशंका। यदि कञो ञकारः न कर्तव्यः तदा उदात्तार्थः नकारः कर्तव्यः। उदात्तत्वसिद्धये नकारः प्रत्यावयवत्वेन क्रियताम्। एवञ्च कण् कण् इत्येवं कर्तव्यम्। नाम कण् इति वा कर्तव्यं, कण् इति वा कर्तव्यम्। ततस्तेवम् उच्यमाने। इदानीं कण् इति नोक्तम्, इदानीम् आदिदात्तस्वरः अपेक्षितः। आदिदात्तस्वरसिद्धये किं कर्तव्यं? कण् इति वा वक्तव्यं, कण् इति वा वक्तव्यम्। आदिदात्तस्वरसिद्धये यदि कण् इत्युच्यते तर्हि कः क्लेशः? कण् इत्युच्यते तर्हि कः क्लेशः नास्ति इति विचारः उच्यते। इदानीं कण् इति प्रत्ययः अस्ति तर्हि अन्यत्र दोषः अस्ति। कण् इत्यत्र कण् इति चवर्गपञ्चमवर्णप्रत्ययः अस्ति तर्हि कुत्रापि दोषः नास्ति। परन्तु कण् इति तवर्गपञ्चमवर्णप्रत्ययः भवति तर्हि दोषः अस्ति। कुत्र इत्युक्ते यवादिभ्यः कण् इति सूत्रं तद्धितेषु उक्तम्। यवादिभ्यः कण्, अत्रापि कण् अस्ति तत्रापि कण् अस्ति, उभयत्रापि कण् अस्ति इति कृत्वा टिड्ढाणिन् इति सूत्रेण अन्ते सूत्रस्य अन्ते कण् ठक् ठञ् कण्यपर्पः इत्यत्र कण् पर्पः इत्येव उच्यते। इदानीं
अस्मिन् सूत्रे कण् इति मास्तु कण् इति प्रत्ययः अस्ति। यदि कण् इति प्रत्ययः नीप् न सिद्ध्यति भवति तर्हि इत्युक्ते इठानीं सूत्रेण नीप् साधनाय तत्रापि कण् इत्युच्यताम्। यदि तत्रापि कण् इत्युच्यते तदा यवादिभ्यः कण् इत्यत्रापि कणः नीप् प्रकृतित्वेन ग्रहणं स्यात्। तदेव अत्र उच्यते। ततश्च एवम् उच्यमाने कण् इति प्रत्ययः उच्यते तर्हि टिठाणीति सूत्रे अपि कण् इत्येव वक्तव्यं। यदि तत्रापि कण् इत्येव प्रत्ययः उच्यते तदा यवादिभ्यः कण् याविका इत्यत्रापि नीप् प्रसज्येत। यव इत्यस्मात् नाम कण् प्रत्यये याविका इति स्त्रियां रूपमस्ति। इदानीं याविका इति सिद्धं रूपं, परन्तु अत्र कण् प्रत्ययः अस्ति इति कृत्वा टिठाणीम् इति सूत्रे कण् अस्ति इति कृत्वा तत्र विद्यमान टिठाणीम् इत्यत्र कणः यवादिभ्यः कण् इति सूत्रेण कण् गृह्येत। तदा यवप्रकृतिक कणन्तादपि नीप् प्रत्ययः भवेत्। तद् बाधनाय अत्र कण् इत्येव वक्तव्यं, कण् इति न वक्तव्यम् इत्युक्तम्। ततश्च एवम् उच्यमाने यावादिभ्यः कण् याविका इत्यत्रापि नीप् प्रसज्येत। अतः तद्विशेषणार्थः ञकारः कर्तव्यः। नाम याविका इत्यत्र बाधनाय टिठाणीम् इति सूत्रे अवश्यं कण् इत्येव वक्तव्यं। टिठाणीम् सूत्रे कण् इत्येव वक्तव्यम् इत्युक्ते अत्रापि प्रत्ययः कण् इत्येव कर्तव्यः। अतः कण् इत्येव क्रियते। तद्विशेषणार्थम् अत्र ञकारः अपेक्षित एव। एतावत्पर्यन्तं कणः ञकारस्य विचारः सम्पन्नः। अनन्तरं नूतनविचारः अत्र आरभ्यते। ननु च दृशेः दर्शनक्रियात्वात् तादृक् तादृशः इत्यादिषु दर्शनक्रिया अस्त्येव। तथा ह्येषां नाम व्युत्पत्तौ तं पश्यति इत्येवं प्रकारं वाक्यम् उपदिश्य आचार्याः प्रत्ययं कुर्वन्ति। नाम इदानीम् अत्र नाम अनालोचने इत्यस्य विचारः अत्र आरब्धः। नाम दृश्यधातोः अर्थः कः इत्युक्ते दर्शनं। दर्शनं नाम चक्षुषा चक्षुषा दर्शनं। नाम दर्शनं नाम किम् इत्युक्ते घटादिपदार्थस्य नाम सूर्यकिरणद्वारा अथवा प्रकाशद्वारा चक्षुरिन्द्रियसंयोगः। चक्षुरिन्द्रियस्य घटादिपदार्थस्य च प्रकाशेन नाम संयोगः भवति तर्हि तद् दर्शनम् इत्युच्यते। अयम् एकः अर्थः। इदानीं दृश्यधातोः दृश्यप्रेक्षणे अहं पश्यामि इत्युक्ते तदेव अर्थः। अहं पश्यामि अहं घटं पश्यामि, अहं पुस्तकं पश्यामि इत्यादिषु मम पुस्तकस्य घटस्य च प्रकाशद्वारा संयोगः अस्ति। तदा एव नाम पुस्तकविषयकं स्पष्टज्ञानं चक्षुषः भवति। चक्षुषा अहं नाम जानामि। चक्षुषः पुनः मनसा साकम् अवश्यं नाम संयोगः अपेक्षितः। चक्षुषा मनसः संयोगः नास्ति तर्हि पुनः अहं पश्यामि इति ज्ञानं मयि नोत्पद्यते। प्रथमं विषय इन्द्रियज्ञानं, विषय इन्द्रियज्ञानानन्तरं मन इन्द्रियज्ञानम्। उभयं ज्ञानम् अपेक्षितं कस्यापि पदार्थस्य ज्ञानाय। विषयेन्द्रियज्ञानं मन इन्द्रियज्ञानं। मन इन्द्रिय विषयेन्द्रियज्ञानं भवति चेत् तत्र नाम जानामि इति नाम प्रतीतिः भवति। अहं जानामि इति प्रतीतिः एवमेव भवति। यदा अन्यतरं नास्ति तर्हि एवं प्रतीतिः न भवति। प्रकाशः नास्ति, घटः अस्ति, सङ्गणकम् अस्ति, पुस्तकम् अस्ति, परन्तु अहं जानामि इति प्रतीतिः नैव भवति। घटः अस्ति, घटस्य सत्ता तु प्रकारान्तरेण ज्ञायते अथवा
स्मृत्या किञ्चित् अनुभूयते। प्रकाशः इतः पूर्वं यदा आसीत् तदा घटः आसीत्, तदा घटः घटेन्द्रियसंयोगः मनेन्द्रियसंयोगश्च तदा जातः। जातं तत् ज्ञानम् इदानीं प्रकाशाभावेपि नाम स्मर्यते। प्रकाशः नास्ति चेदपि पूर्वमासीत् इति धिया स्मर्यते, स्मरणमस्ति तत्र। यदि सर्वात्मना प्रकाशः एव नास्ति, पूर्वमपि ज्ञानं नोत्पन्नं, तर्हि अस्माकं ज्ञानमेव न भवति तत्र घटः अस्ति वा न वा इति। एवं मनसः यदा संयोगः न भवति इन्द्रियस्य, तदापि एवमेव भवति। पुस्तकं पुरतः अस्ति, परन्तु मनः अन्यत्र अस्ति। चक्षुरिन्द्रियं तु पुस्तकं पश्यति, परन्तु पुस्तकप्रतीतिः नाम अस्माकं न। पुस्तकमस्ति परन्तु प्रतीतिः नास्ति। एतत् वयं बहुवारम् अनुभवामः। तदेव पुस्तकमस्ति, पुस्तके अक्षराणि सन्ति, पुस्तके अक्षरेन्द्रियसंयोगः अस्ति प्रकाशद्वारा। अक्षरेन्द्रियसंयोगः अस्ति चेदपि मन इन्द्रियसंयोगः नास्ति इति कृत्वा तदापि न किमपि न अवबुध्यते। अक्षरेन्द्रियसंयोगेन साकं मन इन्द्रियसंयोगः अपि अपेक्षितः। अक्षरेन्द्रियसंयोगः मन इन्द्रियसंयोगः यदा भवति तदा एव अस्माकं प्रतीतिः भवति, अहं जानामि इति प्रतीतिः। एवं तत् ज्ञानं नाम चक्षुरिन्द्रियज्ञानं नाम एवं विधं। नाम चक्षुषः इन्द्रियस्य च संयोगः, एवं मनसः चक्षुषश्च संयोगः। एवं संयोगः अस्ति इति यदा वयं जानीमः तदा अस्माकं प्रतीतिर्भवति, ज्ञानम् उत्पद्यते। एकवारं ज्ञानम् उत्पद्यते चेत् तस्य पुनः स्मरणम् अवस्थाभेदं पुरस्कृत्य भवति। क्वचित् भवति, क्वचित् न भवति। नाम क्रियता नाम दार्ढ्येन सः संयोगः अस्ति इति आश्रित्य अवधिः पुनः तिष्ठति। इदानीं दृष्टं दृढं नास्ति, तर्हि कञ्चित् कारणेन सः स्मर्यते विषयः। एवञ्च ज्ञानपदार्थः नाम चक्षुरिन्द्रियज्ञानं नाम एवं विधम्। इदानीं नाम अत्र अस्त्येव खलु कुत्र तादृक् इत्यत्र नाम त्यादृक् इत्यत्र सर्वत्रापि तमिव पश्यति इति यदा वदामः, अथवा तदिव पश्यति इति वा यदा वदामः, तदापि नाम एवं विधं ज्ञानम् अस्ति एव। तमिव नाम चक्षुषः इन्द्रियेण एवं मनसः एवं चक्षुषश्च ज्ञानमस्ति एव। एवं विधं ज्ञानम् इदानीमपि अस्ति इति कृत्वा अत्र अनालोचने इति वक्तुं कथं वा शक्यते इति प्रश्नः। त्यादृक् त्यादृशः इत्यत्र वा नाम अत्र क्रिया अस्ति, दर्शनक्रिया अस्ति। दर्शनक्रिया कथमस्ति इत्युक्ते विषयेन्द्रियसंयोगेन मनेन्द्रियसंयोगेन च अस्ति दर्शनक्रिया। पश्यति इत्युक्ते अवश्यं भवत्येव। पश्यति इति यदा उच्यते तदा मनेन्द्रियसंयोगः विषयेन्द्रियसंयोगः भवति चेदेव पश्यति इति प्रयुक्तम्। इदानीम् अत्र दर्शनक्रिया अस्ति इत्युक्ते एवंविधसंयोगः अस्ति इति कृत्वा अत्रापि दर्शनमस्त्येव खलु। तर्हि अत्र नाम अनालोचने इति कथम् उच्यते, कथं भवदुक्तकथनं युज्यते इति प्रश्नः। तस्य समाधानम् उच्यते रूढ्या। अत्र अवयवार्थः तमिव पश्यति सैव नाम दृश्यते इत्यादिषु सर्वत्रापि व्युत्पत्तिः केवलं बालानां बोधनाय। वस्तुतः तादृगादयः शब्दाः अपि रूढाः। अत्र अवयवार्थः एवंविधः इति वक्तुं नैव शक्यते। अतः अत्र दर्शनक्रिया अपि नास्ति, दर्शनार्थः अपि नास्ति, क्रिया अपि नास्ति। ननु च दृशेः दर्शनक्रियत्वात् तादृशः इत्यादिषु दर्शनक्रिया अस्त्येव। तथा ह्येषां व्युत्पत्तौ तं पश्यति इत्येवं वाक्यम् उपदिश्य आचार्याः प्रत्ययं नाम कुर्वन्ति। अतः एव इदानीम् अत्रापि दर्शनक्रिया अस्ति इति कृत्वा किमुच्यते, तं पश्यति इत्यभिग्रहः तादृक् इति रूपम्। तं पश्यति इति यदा वदामः तदा अवश्यं तत्रापि क्रिया अस्त्येव। क्रिया अस्त्येव इति कृत्वा अत्रापि अनालोचनं नाम
कथं वक्तुं शक्यते अत्रापि आलोचनमेव अस्ति खलु इत्युक्ते समाधानम् उच्यते वाक्यसमानार्थ वृत्तिर्भवति सा च दर्शनक्रिया ज्ञानार्थिका तत् नाम वृत्तिः वाक्यसमानार्था भवति नाम पदसमानार्था न भवति इत्यर्थः पदसमानार्था तमेव पश्यति अत्र मध्ये विद्यमानपदानाम् अत्र वृत्तिः अर्थबोधकत्वं नास्ति किमर्थं नास्ति इत्युक्ते तस्य कारणम् उच्यते तादृगादयो हि रूढिशब्दप्रकाराः रूढिशब्देषु न अवयवार्थेन भवितव्यं किं तर्हि समुदायार्थेन नाम वाक्यार्थेन वाक्यघटकीभूतपदार्थेन नाम रूढिशब्देषु वृत्तिर्न भवति ज्ञानबोधः न भवति समुदायार्थेन वाक्यार्थेनैव बोधः भवति समुदायेन बोधः भवति अतः एव अवयवार्थो नोपपद्यते अत्र तं पश्यति इत्यर्थः वक्तुमेव न शक्यते किमर्थम् उच्यते इत्युक्ते बालानां बोधनाय उच्यते तावदेव नाम बालानाम् इत्युक्ते प्रथमस्तरे अस्माकं स्पष्टज्ञानाय उच्यते व्युत्पत्त्यर्थस्तु विद्यमानोऽपि अवयवार्थं नाम नोपादत्ते अत्र किञ्चित् प्रकारान्तरेण उक्तं बालानां ज्ञानाय उच्यते इति सिद्धान्तार्थः नाम अन्यत्र ग्रन्थेषु बहुत्र एवम् उक्तम् अत्र किञ्चित् प्रकारान्तरेण उक्तं बालानां स्पष्टज्ञानाय नास्ति व्युत्पत्तिप्रदर्शनं व्युत्पत्तिः प्रदर्श्यते परन्तु व्युत्पत्तौ प्रदर्शितायामपि तत्र विद्यमान अवयवार्थः नान्वेति अवयवार्थं नोपादत्ते न गृह्णाति व्युत्पत्त्यर्थः प्रदर्श्यते चेदपि व्युत्पत्तौ अवयवत्वेन विद्यमानानि पदानि तं तमर्थं समुदाये न बोधयन्ति यथा व्याजिघ्रति इति व्याघ्रः इत्यादौ व्याघ्रः इत्युच्यते व्याघ्रः नाम किम् इत्युक्ते व्याजिघ्रति इति व्याघ्रः इति काचित् व्युत्पत्तिः उच्यते वि आङ् इति उपसर्गद्वयं घ्राधातुः व्याजिघ्रति इति व्याघ्रः इदानीं व्याजिघ्रति इत्यत्र वि उपसर्गस्य अयमर्थः आ इति उपसर्गस्य अयमर्थः घ्राधातोः अयमर्थः इति वक्तुं न शक्यते व्याजिघ्रति इति व्याघ्रः तावदेव इदानीम् अत्र एवम् अत्र अवयवस्य वि इत्यस्य वा आङ् इत्यस्य वा अयमर्थः इति वक्तुं न शक्यते तथा अत्रापि अवयवार्थः वक्तुं न शक्यते तस्मादिह यद्यपि व्युत्पत्त्यर्थं वाक्यस्य दर्शनक्रिया उपदीयते तथाप्यसौ वृत्तौ नास्त्येव व्युत्पत्त्यर्थं विग्रहावस्थायां किञ्चिदिव उच्यते परन्तु वृत्ति विषये नाम समस्त स्थले नाम संपूर्ण वृत्तिप्रसङ्गे कृद्वृत्तिस्थले यादृक् तादृक् इत्यवस्थायां तस्य अर्थः न भवत्येव तथा हि तादृक् तादृशः इत्यादिभ्यः शब्देभ्यः सदृशवस्तुविषये प्रत्ययः उपजायते न तु क्रिया दर्शनक्रियाविषये एवञ्च अत्र इदानीं तादृशः इत्यस्य अर्थः कः इत्युक्ते तत्सदृशः इत्यर्थः इदानीं तत्सदृशः इत्यत्र दर्शनक्रिया नास्ति रूढ्यर्थः तादृक् इत्यत्र तत्सदृशः इति कथम् आगतम् इत्युक्ते वक्तुं न शक्नुमः तथा हि तादृक् तादृशः इत्यादिभ्यः शब्देभ्यः सदृशवस्तुविषये प्रत्ययः उपजायते क्विन् प्रत्ययो वा कन् प्रत्ययो वा सदृशवस्तुविषये भवति अत्र अवयवार्थः नास्ति अतः अत्र दृशधातुः अस्ति दर्शनक्रिया अस्ति इत्यादिकम् अत्र वक्तुं न शक्यते ज्ञानं तु अस्ति दर्शनक्रिया नास्ति तत् सदृशः इति वदामः चेदपि ज्ञानं तत्र भवति ज्ञानं विना किमपि न भवति तत् सदृशः इति वदामः चेदपि ज्ञानमस्ति परन्तु चक्षुरिन्द्रियसंयोगः मन इन्द्रियसंयोगः नास्ति साक्षात् चक्षुरिन्द्रियसंयोगः मन इन्द्रियसंयोगः नास्ति यदा चक्षुरिन्द्रियसंयोगः मन इन्द्रियसंयोगः भवति तदा अयं क्विन् वा कन् वा न भवति इदानीं तं पश्यति इत्यर्थे तद्दर्शः इति रूपे चक्षुरिन्द्रियसंयोगः मन इन्द्रियसंयोगः तत्र अपेक्षितः तद्दर्शः इत्युक्ते
तद्दर्शः अथवा तां दर्शः तद्दर्शः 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 तं दर्शः तत् क्षम्यतां तां पश्यति इति तद्दर्शः तं पश्यति इति तद्दर्शः तत् पश्यति इति तद्दर्शः तथा उक्तम् इदानीं त्रिष्वपि इदानीं पुरतः सः पदार्थः अवश्यं भवितव्यः इदानीं तस्य पदार्थस्य चक्षुरिन्द्रियेण एवं चक्षुरिन्द्रियस्य पुनः मनइन्द्रियेण च संयोगः अवश्यं तत्र भवत्येव एवं यदा चक्षुरिन्द्रिय चक्षुरिन्द्रिय मनसोः एवं वस्तु चक्षुरिन्द्रियोश्च सम्बन्धः यदा भवति तदा तु कन् वा क्विन् वा न भवत्येव तदा अन्येव भवति अतः तत्र तद्दर्शः इत्यत्र तत् सदृशवस्तु इति किमपि नास्ति अहं तद्दर्शः इत्युक्ते तत् सदृशवस्तु ज्ञानवानहम् इति न प्रतीतिः न भवति तद्विषयक चक्षुरिन्द्रिय संयोगजन्य ज्ञानवानहम् इत्येव भवति तद्दर्शः नाम तस्य पदार्थस्य मम चक्षुश्च संयोगः अस्ति एवं मम चक्षुषः मम मनसश्च संयोगः अस्ति तदा एव तद्दर्शः इति उक्तम् इदानीं तादृक् इत्यत्र तथा नास्ति तादृक् इत्यत्र मम चक्षुरिन्द्रियस्य मम मनइन्द्रियस्य च संयोगः नास्त्येव इदानीं तत्र पदार्थस्य चक्षुरिन्द्रियस्य च संयोगः नास्ति तद्दर्शः तादृक् इत्यनेयोः अयं भेदः वस्तुतः अयं विचारः न सम्पन्नः इतोपि चिन्तनीयं तादृशः नाम किम् इत्येव चिन्तनीयम् इदानीं तादृशः इति नाम बहुधा उच्यते अग्रे पुनः व्याख्यानेषु उच्यते परन्तु इदं वयम् आरम्भे एव स्मः इतोपि चिन्तनं कर्तव्यम् एवम् अत्र न्यासं समापयामः समानान्योश्चेति वक्तव्यम् समानान्योश्च शब्दयोः उपपदयोः दृशेः क्विन् कनौ प्रत्ययो भवतः इत्येतत् अर्थरूपं व्याख्येयम् इत्यर्थः तस्य वाक्यस्य तदिदं व्याख्यानं पूर्वसूत्रादिः चकारः अनुवर्तते स च अनुक्तसमुच्चयार्थः तेन सामान्य अन्ययोः उपपदयोः दृशेः क्विन् कन् प्रत्ययो भविष्यतः इदानीम् अत्र वार्तिकरीत्या नूतनतया वक्तव्यं विधिः नाम समानशब्दे उपपदे अन्यशब्दे च उपपदे दृशधातोः क्विन् प्रत्ययः कन् प्रत्ययस्य भवतः इति वक्तव्यम् इति गौरवं किञ्चित् नूतनतया वक्तव्यम् इत्युक्ते गौरवम् अतः अत्र न्यासकारैः किं क्रियते अत्र गौरवं नास्ति सूत्रतः एव अर्थः लभ्यते कथं लभ्यते इत्युक्ते पूर्वसूत्रे क्विञ्चाञ्च इत्यत्र चकारः अस्ति चकारः अत्र आनीयते एवञ्च किं भविष्यति अत्र चकारः आगच्छति तर्हि त्यदादिषु दृशेः त्यदादिषु च दृशेः अनालोचने कञ्च इत्यस्ति त्यदादिषु च इत्युक्तम् इति कृत्वा अत्र चकारः केवलं त्यदादिषु उपपदेषु एव दृशधातोः क्विन् प्रत्ययः कन् प्रत्ययः इति नास्ति त्यदादि भिन्ने उपपदेपि क्विन् कन् प्रत्ययो भवतः इत्यर्थः भवति अत्र वस्तुतः अन्ते कञ्च इत्यत्र चकारः अस्ति परन्तु अत्र अन्यचकारमपि स्वीकृत्य एवं वक्तुं शक्यते इति आशङ्का अतः त्यदादिषु च दृशेः अनालोचने कञ्च त्यदादिषु च इति अत्र चकारः त्यदादिषु उपपदेष्वपि दृशधातोः कन् प्रत्ययो भवति इदानीं त्यदादिष्वपि इत्युक्तत्वात् अधुना समानान्ययोः ग्रहणं भविष्यति पुनः अत्र शङ्का अपि न कस्य ग्रहणमिति कः वदेत् व्याख्यानमेव चरणम् इदानीं चकारेण अनुक्तस्य ग्रहणं भवति इति ज्ञायते यतः चकारस्य शक्तिः तथा अस्ति च इति यदा उच्यते अत्र अनुक्तं किञ्चित् अस्ति तदपि अत्र दृश्यते इति च इत्यनेन ज्ञायते च शब्दस्य महिमा सः इदानीम् अनुक्तः अयमेव इति कथं ज्ञायते अनुक्तः समान एव तत्र तु पुनः व्याख्यानमेव शरणम् अत्र समान इत्येव इति वक्तुं तु किञ्चित् विशिष्य व्याख्यानम् इत्युक्ते
शिष्टलक्ष्यप्रयोगानुगुणं चिन्तनं बहुविधं पर्यालोचनं तदेव व्याख्यानं तच्च अस्माभिः कर्तुं न शक्यते पतञ्जल्यादिभिः कृतमिति कृत्वा तदेव अस्माकं प्रमाणभूतम् एवं सदृशः समानस्य तदेव सर्वमपि ट्रैल् एण्ड् एरर् मेथड् द्वारा इदमस्ति तर्हि शिष्टलोकम् अङ्गीकरोति वा न वा इदं स्वीकुर्मः तर्हि शिष्टलोके अस्ति वा न वा तत् एतत् कर्तव्यम् एतत् न क्रियते तर्हि व्याख्यानमेव शरणं तदेव आस्तिकं प्रथमस्तरीयाणां गतकक्षायां प्रगतकक्षा अस्माकं तु सर्वाणि सूत्राणि सर्वाणि वार्तिकानि सर्वाणि वचनानि च अपेक्षितानि यदा वयम् अमुं स्थानम् अतिक्रम्य अग्रे सरामः तदा नापेक्षितानि इति वक्तुं शक्यते परन्तु तदापि साहसमेव इदं नापेक्षितम् इति पतञ्जलिना उक्तमिति कृत्वा मया वक्तुं तु कदापि स्वप्नेपि न शक्यते पतञ्जलिना उक्तमित्युक्ते नाम तैः तत्तु वक्तुं शक्यते मया तु न वक्तव्यम् एतत् इतोपि चिन्तनीयम् एतत् सर्वं चिन्तनीयमेव अत्र किमपि नास्ति वयं किमपि सूत्रं पश्यामः तर्हि अन्ततो गत्वा तत्रैव तिष्ठति वयं चिन्तयेम इत्यत्रैव गच्छति अस्तु केषां प्रश्नः अस्ति तर्हि प्रष्टुं शक्यते अन्यथा वयम् अग्रिमकक्षायां मेलिष्यामः नमो नमः एकं क्षणं पुनः सोमवासरे वा अस्माकं कक्षायाः वासरः परिवर्त्यते तर्हि भवतु वा शक्यते वा मंगलगुरु शनिवासरयोः शनिवासरेषु भवति तर्हि अहं किञ्चित् विचिन्त्य वदिष्यामि एवं धन्यवादाः अहं किञ्चित् विचिन्त्य समूहे एव सन्देशं प्रेषयामि नमो नमः ಎಲ್ಲ ಕುಚ್ಚಿಗೆ ಪಡ್ಕೋ ರೋಗ ಬಸ್ತೆ ಸಕಲ ರೋಗದ ಮಂಚನ ಪಡ್ಕೋ నువ్వు కుర్చీలో పడుకోకు మన నొప్పి వస్తుంది మంచం పడుకో బెటర్ పెట్టుకుంటా నేను అందరు ఇప్పుడు 10 అయిపోతుంది 9 పో అయిపోతాను టైం అది బాగా అకౌంట్లో ఉంటారు